नियति कृत नियम रहितां ह्लादैकमयीमनन्य परतंत्रां नवरस रुचिरां निर्मितिमा ददति भारती कवेर्जयति। अद्य काव्यप्रकाशे काव्यप्रयोजनं विचारणीयं वर्तते। काव्यप्रकाशे यद् वर्तते तत्र कारिकायाः अवतरणवाक्यं वर्तते इहाभिधेयं सप्रयोजनम् इत्याह। इह इति शब्देन अयं ग्रन्थः ग्राह्यः काव्यप्रकाशः। अत्र ग्रन्थे अभिधेयं यत् वर्तते अभिधातुम योग्यं निरूपणीयं यत् वर्तते तद् अस्ति काव्यम्। अभिधेयपदेन अस्य ग्रन्थस्य विषयः काव्यं गृह्यते। तत्र अर्थः भवति अस्मिन् ग्रन्थे यत् काव्यं वर्तते तत् सप्रयोजनम् अस्ति। प्रयोजनैः सह वर्तते इति सप्रयोजनम्। सप्रयोजन शब्दे बहुव्रीहिः समासः वर्तते। तेन सहेति तुल्ययोगे इति सूत्रेण समासो भवति। अस्ति इति क्रियापदम् अध्याहार्यम्, अतः अर्थः भवति अस्मिन् काव्यप्रकाशग्रन्थे काव्यं प्रयोजनसहितम् अस्ति। अर्थात् काव्यस्य प्रयोजनमपि भवति। निष्प्रयोजनं काव्यं नास्ति। एवं इह अस्मिन् ग्रन्थे अभिधेयं काव्यं प्रयोजनसहितम् अस्ति इति यः वाक्यार्थः वर्तते स वाक्यार्थः इति पदेन परामृश्यते। काव्यस्य प्रयोजनवत्ता या वर्तते सा इति शब्देन अत्र परामृष्टा भवति। अतः अर्थः भवति काव्यप्रकाशे विषयभूतं यत् वर्तते काव्यं तस्य प्रयोजनं भवति इति। एवं अनेन प्रकारेण इति वाक्यार्थं काव्यस्य प्रयोजनवत्तारूपं वाक्यार्थम् आह। कः आह? कर्तृपदं मंगलाचरणस्य अवतरणवाक्यतः अनुवर्तनीयं। तेन अर्थः भवति ग्रंथकृत आह। किम आह? तत्र वाक्यार्थः कर्म वर्तते कि काव्यस्य प्रयोजनवत्ता अस्ति। काव्यं सप्रयोजनं वर्तते इति ग्रंथकारः आह। यद्यपि अत्र काव्यप्रकाशग्रन्थस्य प्रयोजनं वक्तव्यं, यतो हि यः ग्रन्थः लिख्यते तत्र ग्रन्थे जिज्ञासूनां प्रवृत्तिः भवेत्। एतदर्थम् अनुबन्धचतुष्टयम् उच्यते। तत्र विषयः प्रयोजनं
चापि स्तः। अतः अत्र काव्यप्रकाशग्रन्थस्य प्रयोजनं वक्तव्यम् अस्ति, किन्तु काव्यप्रकाशस्य प्रयोजनम् अत्र न उच्यते, अपितु काव्यप्रकाशे प्रतिपाद्यः यः वर्तते विषयः, तस्य विषयस्य काव्यस्य प्रयोजनम् अत्र प्रतिपाद्यते। अत्र किं रहस्यं तर्हि इदं वक्तुं शक्यते, अयं ग्रन्थः काव्यप्रकाशः काव्यं बोधयति, काव्यस्य प्रकाशनम् अस्य प्रयोजनं वर्तते। ज्ञाते काव्ये किं लभ्यते इति काव्यस्य प्रयोजनस्य कथनेन ग्रन्थस्यापि प्रयोजनम् उक्तं भवति। यतो हि अयं ग्रन्थः काव्यं प्रकाशयति, काव्यज्ञानेन यशः प्रभृतयः अर्थाः लभ्यन्ते, यशः प्रभृतीनि प्रयोजनानि लभ्यन्ते। एवं यत् काव्यस्य प्रयोजनं तदेव अस्य ग्रन्थस्य प्रयोजनम्। अतः काव्यप्रयोजने उक्ते सति ग्रन्थप्रयोजनमपि स्वयमेव उक्तं भवति। अतः पृथक् रूपेण ग्रन्थस्य प्रयोजनं नोक्तम्। नाम्नैव काव्यप्रकाशनरूपं काव्यबोधनरूपं प्रयोजनम् अस्य ग्रन्थस्य प्रकटितं भवति। अस्तु, अग्रे काव्यप्रयोजनप्रतिपादिका कारिका वर्तते। काव्यं यशसेऽर्थकृते व्यवहारविदे शिवेतरक्षतये सद्यः परनिर्वृतये कान्तासंमिततया उपदेशयुजे। अस्यां कारिकायां काव्यम् इति एकं पदं वर्तते, तत्प्रथमान्तम् अस्ति। एतदेव कर्तृपदं विद्यते। अत्र क्रियापदं किमपि नास्ति, अतः अस्ति भवति इति स्वयं योजनीयम्। तेन वाक्यं भवति काव्यं भवति। काव्यं यत् वर्तते तत् भवति, तत् अस्ति। तर्हि कस्मै काव्यम् अस्ति? तर्हि उक्तं वर्तते यशसे। अत्र अनेकानि वाक्यानि खण्डशः करणीयानि। काव्यं यशसे भवति इति एकं वाक्यम्। अत्र यशशब्दात् चतुर्थी या वर्तते, सा चतुर्थी जनकतां वदति। अतः अर्थः भवति काव्यं यत् वर्तते तत् यशसः जनकं भवति। काव्यात् यशः उत्पद्यते। यशोनिष्ठजन्यता निरूपिता जनकता काव्ये वर्तते। काव्यं यशसः जनकम् इत्यर्थः। इति वाक्यार्थः एकः निष्पन्नः। काव्यं यशसः जनकम्। द्वितीयं वाक्यं भवति
काव्यम अर्थकृते भवति। अत्र अर्थकृत इति शब्दः वर्तते। तत्र कृत इति भावक्विप प्रत्ययान्तः वर्तते। कर्तरि यत्र क्विप नास्ति, अतः कृत शब्दस्य अर्थः करणं, जननम्, उत्पत्तिः इति अर्थः ग्राह्यः। एवं नास्ति यत् यः अर्थं करोति तस्मै काव्यं भवति। अतः अर्थजननाय काव्यं भवति। अर्थस्य जनकं भवति काव्यम् इति अर्थः भवति। अर्थकरणाय तो अर्थकृते भवति। काव्यात् अर्थः लभ्यते। यद्यपि सर्वे कवयः यशः अर्थं वा विचिन्त्य निर्धार्य काव्यं न रचयन्ति, किन्तु काव्यस्य एष वर्तते स्वभावः यत् काव्यात् अर्थोपि लभ्यते। एवं च यशः तु लभ्यते एव। यशः यस्य भवति, यावत् भवति अस्मिन् लोके तावत् स स्वर्गे लोके महीयते इत्यादि सिद्धान्तः वर्तते। अस्तु काव्यम् अर्थकृते भवति, अर्थस्य धनस्य करणाय भवति। अर्थः भवति लाभ विषयः पदार्थः। एवं तृतीयं वाक्यं भवति काव्यं व्यवहार विदे भवति। व्यवहारः वर्तते आचारः। केन सह कः आचारः करणीयः, पित्रा सह मात्रा सह कथं व्यवहरणीयं, कथम आचरणीयम्, एवं राज्ञा प्रजाभिः सह कथम आचरणीयम् इत्यस्य ज्ञानं काव्यात् भवति। तो व्यवहारस्य विद, अत्रापि क्विप प्रत्ययान्तः विद इति शब्दः भावार्थकः वर्तते। विद इति पदस्य अर्थः अस्ति ज्ञानम्। काव्यं व्यवहारस्य ज्ञानाय भवति। अत्रापि चतुर्थी सर्वत्र जनकतां जन्यजनक भावं संबंधं वा बोधयति। काव्यं व्यवहारज्ञानस्य जनकं भवति इति वाक्यार्थः संपद्यते। काव्यं व्यवहारविदे भवति, व्यवहारस्य ज्ञानं जनयति इत्यर्थः भवति। रामायणादि पठनेन रामादिवत् प्रवर्तितव्यं, न रावणादिवत् इति आचारस्य व्यवहारस्य ज्ञानं भवति। पुनः चतुर्थं वाक्यं भवति काव्यं शिवेतरक्षतये भवति। शिवेतरस्य क्षतिं जनयति। अत्रापि चतुर्थी जनकता संबंधं वदति। शिवेतरक्षयस्य जनकं भवति काव्यं।
शिवम मंगलम उच्यते शिवात् इतरत भिन्नम अशिवम वर्तते अमंगलम वर्तते तस्य क्षतिः विनाशः इत्यर्थः अस्ति। शिवात् मंगलात् इतरस्य अन्यस्य अमंगलस्य क्षतये काव्यं भवति एवं काव्यं शिवेतर क्षतये भवति इति वाक्यार्थः संपद्यते। ततः वाक्यार्थः भवति अपरः अपरम वाक्यं भवति काव्यं परनिर्वृतये भवति। निर्वृति शब्दः अत्र आनन्दस्य बोधकः वर्तते। आत्मनः वृत्तिः आवरणं यदा निष्क्रान्तं भवति तदैव आनन्दस्वरूपः आत्मा अनुभूयते। वृत्तेः निष्क्रान्ताः वृत्तेः निष्क्रान्ता वा निर्वृतिः भवति। अस्तु निर्वृतिशब्दः योगरूढः आनन्दस्य बोधकः वर्तते। तत्र निर्वृतिः आनन्दः वा त्रिधा भवति इति पूर्वं प्रतिपादितम् अस्ति। एकः आनन्दः लौकिक वस्तुप्राप्तिजन्यः भवति। 100 ते दास्यामि, 1000 ते दास्यामि इत्यादि वाक्यार्थ ज्ञानेन आनन्दः भवति। तो लौकिक वस्तु लाभ जन्यः यः आनन्दः स तु लौकिकः वर्तते। एवं एकः आनन्दः पारमार्थिकः यः मोक्षदशायाम् अनुभूयते स आनन्दः निरतिशयः उच्यते। यतो हि तस्मात् आनन्दात् अधिकः कश्चनापि आनन्दः न वर्तते। काव्यजन्यः यः आनन्दः वर्तते स मध्यवर्ती वर्तते। स ब्रह्मानन्दापेक्षया सातिशयः वर्तते। किन्तु लौकिकः यः विषयजन्यः आह्लादः ततः उत्तरः अस्ति, उत्कृष्टः वर्तते, लोकात् उत्तरः अस्ति। अतः परशब्देन अत्र लोकोत्तरत्वं ग्राह्यम्। अतः अर्थः भवति कि पराचासौ या निर्वृतिः कर्मधारय समासः यत्र कर्तव्यः। परा परशब्देन अत्र लोकोत्तर पदार्थः ग्राह्यः। अतः लोकोत्तरा या वर्तते निर्वृतिः, आनन्दः यः वर्तते स रसास्वादरूपः स्थायी भावास्वादजन्यः वा इति अग्रे प्रतिपादयिष्यते। तो लोकोत्तरानन्दाय काव्यं भवति। काव्यं लोकोत्तरम् आनन्दं जनयति। अत्रापि चतुर्थ्या जनकता संबंधः उच्यते। परनिर्वृतेः जनकं भवति काव्यं। तर्हि एषा परा निर्वृतिः कदा लभ्यते? तर्हि उच्यते सद्यः शीघ्रं काव्यपठनानन्तरं काव्यभावनानन्तरम् एव झटिति एष लोकोत्तरः आनन्दः लभ्यते। तत्र यः स्वर्गादिप्राप्तिजन्यः यः आह्लादः स कालान्तरे भवति। कश्चित् अस्मिन् जन्मनि यागं करोति, तदनन्तरं
तत्र आत्मनि अपूर्वः उत्पद्यते, अतः देहपातादनन्तरं तत्र स्वर्गप्राप्तिः भवति। एवं लौकिकः अपि आनन्दः तथा सद्यः न प्राप्यते, अतः सद्यः इति उक्तम्। सद्यः इति अव्ययपदं यद् वर्तते तत् भवति इति क्रियायाः विशेषणं भवति। सद्यः भवति काव्यं परनिर्वृतये सद्यः भवति। केचन सद्यः पदार्थस्य अन्वयं चतुर्थी वाच्यायां जनकतायां कुर्वन्ति, अतः अर्थः भवति कि सद्यः परनिर्वृत्तिं जनयति। काव्यं सद्यः पठनानन्तरमेव परनिर्वृत्तिं जनयति। अतः एतत् वाक्यं निष्पन्नं काव्यं परनिर्वृत्तये सद्यः भवति अथवा सद्यः परनिर्वृत्तये भवति। शीघ्र लोकोत्तरानन्दजननाय भवति। पुनः अन्तिमं वाक्यं वर्तते काव्यं भवति कस्मै भवति, उपदेशयुजे भवति। अत्रापि क्विप् प्रत्ययान्तः यत्र युज् शब्दः तस्य अर्थः योगः। अतः काव्यम् उपदेशस्य युजे योगाय भवति। काव्यम् उपदेशं जनयति। युज् शब्देन युक्तार्थः अपि ग्राह्यः वर्तते। तेन टीकाकारैः लिख्यते युक्तम् उपदेशं काव्यं ददाति। काव्यं युक्तोपदेशाय भवति। काव्यम् उपदेशयोगाय भवति। तत्र कथं भवति? तत्र काव्यस्य उपमा दीयते। कान्ता संमिततया, कान्ता या भवति रमणी सुंदरी या स्त्री भवति, तया संमितत्वं तुल्यत्वं काव्ये वर्तते। काव्येन संमितं काव्येन तुल्यं तत् काव्ये कान्ता संमितम् अत्र काव्यं वर्तते। कान्ता संमितत्वं कान्तातुल्यत्वं तत्र काव्ये भवति। यथा कान्ता आनन्दजननद्वारा हावभावप्रदर्शनेन आह्लादयन्ती स्वकीयं पतिं वल्लभं वा सदुपदिशति, तथैव काव्यं रसानन्दजननद्वारा रामादिवत् प्रवर्तितव्यं न रावणादिवत् इति उपदिशति। एवं अत्र काव्यप्रयोजन कारिकायाम् एतानि वाक्यानि भवन्ति। काव्यं यशसे भवति इति एकं वाक्यं, काव्यम् अर्थकृते भवति इति द्वितीयं वाक्यं, काव्यं व्यवहारविदे भवति इति तृतीयं वाक्यं, काव्यं शिवेतरक्षतये भवति इति चतुर्थं वाक्यं, काव्यं परनिर्वृतये सद्यः भवति इति पंचमं वाक्यं, काव्यं कान्तासंमितत्वेन कान्तातुल्यत्वेन उपदेशयुजे भवति इति अन्तिमं वाक्यम् अत्र वर्तते। एवं कारिकायां
विद्यमानानि यानि पदानि सन्ति तेषाम् आपाततः अर्थाः अत्र उक्ताः। तत्र कारिकायाः अस्याः वृत्तिग्रन्थः अग्रे प्रारभ्यते। कारिकया कः कः अर्थः सूच्यते, कोऽर्थः बोध्यते इति वृत्तिग्रन्थेन अग्रे प्रतिपाद्यते। तत्र वृत्तिग्रन्थवाक्यं दीर्घम् अस्ति। कालिदासादीनामिव यशः श्रीहर्षादेर्धावकादीनामिव धनं राजादिगतोचिताचारपरिज्ञानम् इत्यादि। तत्र एकं वाक्यं वर्तते, अस्ति करोति। अत्र करोति जनयति इति क्रियापदं वर्तते। क्री धातुना चतुर्थ्यर्थः अत्र व्याख्यातः। यशसे इत्यत्र चतुर्थ्या यः अर्थः उत्पादनरूपः जननरूपः अर्थः उक्तः, स एव करोति इति क्री धातुना अत्र व्याख्यातः। करोति जनयति उत्पादयति। किं कर्तृपदम् अत्र वृत्तिवाक्ये किं वर्तते? तर्हि अस्ति काव्यं। काव्यं करोति, काव्यं जनयति इति वाक्यार्थः वर्तते। तत्र काव्यपदस्य निर्वचनं वर्तते। कीदृशं तत् काव्यं भवति? तत् उच्यते लोकोत्तर वर्णना निपुण कवि कर्म। काव्यपदं योगरूढ़ं। कवेः कर्म काव्यम् इति व्युत्पत्ति भवति। ब्राह्मणादित्वेन कविशब्दात् कर्मणि अत्र स्यै प्रत्ययः वर्तते। तत् कवेः कर्म काव्यं केवलः योगार्थः अत्र ग्रहीतुं न शक्यते। अन्यथा कवेः भोजनादिरूपं यत् कर्म वर्तते तदपि काव्यपदेन अभिहितं स्यात्। अतः योगरूढ़म् इदं पदम् अस्ति। तत्र निर्वचनम् अस्ति लोकोत्तर वर्णना निपुण कवि कर्म। अत्र लोकोत्तर शब्देन रसः ग्राह्यः। लोकोत्तरः यः वर्तते रसः, तस्य लोकोत्तरस्य रसस्य या वर्णना या विभावादि संयोजनेन ज्ञापना वर्तते। अतः लोकोत्तर वर्णना या अस्ति, लोकोत्तरस्य रसस्य अभिव्यंजना या वर्तते, तत्र निपुणं समर्थं यत् वर्तते कवि कर्म। अत्र व्याख्याकाराः केचन लोकोत्तर वर्णना निपुणं कवि कर्म इति विग्रहं कुर्वन्ति। काव्यं किं वर्तते तो लोकोत्तर वर्णनायां लोकोत्तरा लोकात् उत्कृष्टा या वर्णना रसादेः उपस्थापना या वर्तते, तत्र समर्थम यत् वर्तते कवि कर्म विभावादि संयोजनम, अर्थात
कवि व्यापार विषयो शब्दार्थो तदेव अत्र काव्यपदेन ग्राह्यम्। किंतु भट्टतौतः यः वर्तते स लोकोत्तर वर्णना निपुण इति निपुणत्वं कवौ योजयति। कविः कः भवति? यः लोकोत्तर वर्णना निपुणः भवति। तो लोकोत्तर वर्णनायां निपुणः यः वर्तते कविः, तस्य कवेः कर्म विभावादि संयोजनं काव्यं कथ्यते। अर्थात व्यापारस्तु काव्यं न कथितः अपितु व्यापार विषय विभावादि संयोजन रूप व्यापार विषयो यो वस्तः शब्दार्थो तदेव काव्यम् इति वक्तुं शक्यते। भट्टतौतेन कवेः लक्षणं कृतम् अस्ति लोकोत्तर वर्णना निपुणः यः स एव कविः। एवं लोकोत्तर वर्णना निपुणत्वं कवौ एव स्वीकृतम्। प्रज्ञा नवनवोन्मेष शालिनी प्रतिभा मता तदनुप्राणना जीवत वर्णना निपुणः कविः इति। पंडितराज जगन्नाथेनापि रसगंगाधरस्य द्वितीयानने लोकोत्तर वर्णना निपुणत्व लक्षणम् एव कवित्वं प्रतिपादितं। यदा अर्थशक्ति मूलध्वनेः अन्ये भेदाः तत्र निराक्रियन्ते। यदस्तु काव्यं करोति, काव्यं किम् अस्ति? तर्हि लोकोत्तर वर्णना निपुणः यः कविः तस्य कर्म वर्तते। एवं काव्यस्य काव्यपदार्थस्य व्युत्पत्तिः अत्र रूढार्थः अपि सूचितः एवं च योगार्थः अपि सूचितः। तदेव कर्म काव्यं भवितुम् अर्हति कवेः यत् लोकोत्तर वर्णनायां निपुणं भवति। एवं अत्र लोकोत्तर वर्णना निपुणं यत् काव्यं तत् काव्यं करोति। तर्हि किं किं करोति इति अत्र उच्यते। यशः करोति। लोकोत्तर वर्णना निपुणं निपुण कवि कर्म रूपम यत् काव्यम तत् कीर्तिं करोति। यश अत्र द्वितीयान्तं पदं सर्वं वर्तते। यशः धनम। तो यशः करोति तो केषामिव यशः करोति? कालिदासादीनामिव। कालिदासादयः ये कवयः सन्ति, यद्यपि आदिकविः वाल्मीकिः, किन्तु तस्य यशसः कारणं काव्यमेव नास्ति, ऋषित्वम् अपि तत्र कारणं वर्तते। अतः कविपदेन लोके आदौ कालिदासः एव गृह्यते। अतः कालिदासः आदिः येषां तेषामिव काव्यकर्तुः यशः करोति। पुनः अर्थकृते इति पदं कारिकायाम् अस्ति। तस्य अर्थकृते इत्यस्य विवरणं क्रियते धनम्। अर्थपदस्य विवरणम् अस्ति धनं करोति। अत्रापि उच्यते केषामिव तो धावकादीनाम् इव। धावकादयः कवयः धनं यथा प्राप्तवन्तः तत्र
प्रसिद्धि एषा वर्तते एव यत् धावकनामकः कश्चन कविः रत्नावलीनामिकां नाटिकां विरचय्य हर्षाय प्रत्तवान् ततः प्रचुरं धनं लब्धवान्। अतः श्रीहर्षादेः इति उक्तं। श्रीहर्षादेः अत्र पंचमी वर्तते। श्रीहर्षादेः धनं यथा धावकादीनां कवीनां लब्धम, तो श्रीहर्षादेः धावकादीनाम् इव धनं करोति। पुनश्च व्यवहार विधे इत्यस्य व्याख्यानं वर्तते राजादि गतोचिताचार परिज्ञानम। राजा दीन गतः यः वर्तते उचितः आचारः व्यवहारः राज्ञा मंत्रिभिः मंत्रिणा राजभिः पित्रा पुत्रैः पुत्रैः पित्रा च एवं कथम आचारः कर्तव्यः कथम व्यवहारः कर्तव्यः तस्य व्यवहारस्य राजादिगतानाम् उचिताचाराणां लोकशास्त्रसम्मतानाम् आचाराणां व्यवहाराणां परिज्ञानं परितो ज्ञानं काव्यं करोति। पुनः शिवेतरक्षतये इति यदस्ति तस्य विवरणं क्रियते। आदित्यादेः मयूरादीनामिव अनर्थ निवारणम्। अत्र शिवेतर शब्दः यः वर्तते तस्य विवरणं वर्तते अनर्थ शब्देन। अनर्थः यः भवति अनिष्टः अनिष्टं यत् भवति तस्य निवारणं काव्यं करोति। क्षति शब्दस्य विवरणं वर्तते निवारणं। काव्यं अनर्थस्य अनिष्टस्य रोगादेः निवारणं करोति। केषामिव तर्हि उच्यते मयूरादीनामिव। अत्र जनश्रुतिः प्रसिद्धा एव वर्तते। मयूरनामा कविः कुष्ठरोगग्रस्तः जातः। अतः स सूर्यशतकं प्रणिनाय तेन कुष्ठरोगात् असौ मुक्तः। अतः प्रसिद्धिवशात् मयूरस्य प्रथमं नाम गृह्णाति मम्मटः। तो मयूरादयः ये सन्ति मयूरः आदिः येषां तेषाम् इव काव्यकर्तुः अनर्थ निवारणं काव्यं करोति। कस्मात् अनर्थ निवारणं जातं तर्हि पंचम्या उच्यते आदित्यादेः। आदित्यादयः एवं अन्येपि आदित्यः सूर्यः सूर्यादयः ये देवाः सन्ति ततः यथा मयूरादीनाम् अनर्थस्य निवारणं जातं तथैव कवेः अपि काव्यकर्तुः अपि अनर्थ निवारणं काव्यं करोति। पुनः सद्यः परनिर्वृतये इति यदुक्तं तस्य विवरणं क्रियते। सकलप्रयोजनमौलीभूतं समनन्तरमेव रसास्वादनसमुद्भूतं विगलितवेद्यान्तरम् आनन्दं करोति। काव्यम् आनन्दं करोति आनन्दं जनयति। कीदृशम् आनन्दं जनयति तर्हि अत्र निर्वृतिपदार्थः आनन्दशब्देन यत्र व्याख्यातः। सद्यः परनिर्वृतये इति कारिकायां त्रीणि पदानि सन्ति। सद्यः अस्ति, पुनः समासान्तर्गतं परशब्दं परपदं वर्तते, पुनः निर्वृति। अतः तत्र निर्वृति
पदम यदस्ति तस्य विवरणम आनंदम इति पदेन कृतम। आनंदम करोति, किंतु पर शब्दः यह उक्तः तेन आनंदे परत्वं लोकोत्तरत्वं विवक्षितं, तत्र परपदार्थः उच्यते। कीदृशम् आनंदम तो विगलित वेद्यांतरम। विगलितं भवति अन्यत् वेद्यं यस्मिन् तादृशम् आनंदम। तत्र रसास्वादः यदा भवति तदा यः रसः आस्वाद्यते तस्य ये विभावादयः सन्ति ते तु ज्ञायन्ते एव। विभावाद यदा शृंगाररसस्य आस्वादः तदा शृंगाररसस्य नायकादयः विभावाः भाषन्ते, किंतु तदतिरिक्ताः घटपटादयः पदार्थाः अन्ये विषयाः अन्ये ज्ञेयाः ये पदार्थाः भवन्ति ते तत्र न भाषन्ते। अतः कीदृशम् आनंदम तो विगलितं च्युतं समाप्तं वेद्यांतरम अन्यत् वेद्यम। रसानुकूल विभावादि भिन्नं वेद्यं वस्तु यस्मात् विगलितं भवति तादृशम् आनंदम। यत्र आनंदे अन्यस्य पदार्थस्य भानं न भवति, विभावादि व्यतिरिक्तस्य पदार्थस्य भानं न भवति। अतः विगलित वेद्यांतरम आनंदम करोति। अयम आनंदः कथम उत्पद्यते तर्हि उक्तम रसास्वादन समुद्भूतम। अत्र रसपदार्थः स्थायी भावो वर्तते। केषाञ्चित् मते रसः आस्वादश्च एक एव पदार्थः। अतः रसस्य आस्वादः कथं भवेत्? अतः व्याख्यानं केचित् कुर्वन्ति रसस्य स्थायी भावस्य यः आस्वादः वर्तते चर्वणा, तेन आस्वादनेन प्रकाशितः सम्यक् रूपेण उद्भूतः प्रकाशितः यः आनन्दः भवति तम आनन्दं रसास्वादन समुद्भूतम आनंदम काव्यम करोति। केचन अन्यथा व्याख्यान्ति आस्वादनं वर्तते आस्वादः सुखस्वरूपं वर्तते। अतः रसः एव आस्वादन रूपः आनंद रूपः इति व्याख्यानं सम्यक् न भाति। यतो हि आनन्दात् आनन्दस्य अत्र कथम उत्पत्तिः स्वीकरणीया। अतः रसस्य आस्वादनेन समुद्भूतं स्थायी भावस्य आस्वादनेन समुद्भूतं। मम्मटेन व्यक्तः सतैः विभावाद्यैः स्थायी भावो रसः स्मृतः। तो स्थायी भावः एव रसपदार्थेन तत्र प्रतिपादितः वर्तते। अतः रसचंद्रिकायाम् उक्तं वर्तते रसगंगाधरस्य मम्मटादीनां मते रसस्य आस्वादस्य च भेदः वर्तते। तत्र किं युक्तत्वम् अयुक्तत्वं वा इति बहु विचारणीयं भवति। प्रकृते तु काव्यप्रकाशः विचार्यते। अस्तु, तो रसस्य स्थायी भावस्य अथवा रसः एव आस्वादनम् आस्वादरूपः यः रसः वर्तते तेन समुद्भूतं प्रकाशितं आनंदं जनयति। सद्यः पदार्थं व्याख्याति समनन्तरमेव काव्य पठनानन्तरमेव समनन्तरमेव इति
सद्यः पदस्य व्याख्यानं वर्तते। ईदृशम् आनन्दं पुनः कीदृशम् आनन्दं तो सकल प्रयोजन मौलीभूतम्। सकलानि यानि अन्यानि यशः प्रभृतीनि प्रयोजनानि यत्र उक्तानि सन्ति तेषु सकलेषु प्रयोजनेषु मौलीभूतम् अर्थात् श्रेष्ठम्। शरीरे मौलिः शिरः यत् वर्तते तत् श्रेष्ठम् अंगम् उच्यते। अतः मौली शब्देन अत्र श्रेष्ठता गम्यते। तो सकल प्रयोजन मौलीभूतम्, सकलेषु प्रयोजनेषु श्रेष्ठम् आनंदं करोति। यशः प्रभृतीनि यावन्ति अन्यानि प्रयोजनानि उक्तानि तानि कारणान्तरतोऽपि भवन्ति। यथा यशः काव्यादेव न भवति अपितु यशः अन्येनापि कर्मणा इष्टापूर्तादिना एवं गृह निर्माणादिना देवालय निर्माणादिनापि तत्र यशः भवति। एवं अर्थः अपि कारणान्तरतः भवति, वाणिज्यादिनापि अर्थः भवति। एवं शिवेतरक्षतिः अपि अन्यस्मात् कारणात् संभवति। व्यवहारज्ञानमपि अन्यस्मात् वृद्धव्यवहारात् संभवति। तथा उपदेशोऽपि अन्येभ्यः भवति। अतः अत्र यः लोकोत्तरः आनन्दः लभ्यते, यस्य आनन्दस्य विचारः यत्र क्रियते, यः परनिर्वृत्ति शब्देन उक्तः स आनन्दस्तु काव्यमात्रजन्यः भवति, काव्यादेव स उत्पद्यते। अतः सकलेषु प्रयोजनेषु मौलीभूतम् आनन्दं करोति इति अत्र उक्तम्। किंच समेषां यशः प्रभृतीनां प्रयोजनानां पारयन्तिकं फलम् आनन्दः एव भवति। आनन्दाय एव सर्वे यतन्ते, आनन्दाय एव समेषां प्रवृत्तिः भवति। अतः आनन्दः यः वर्तते स सकलेषु प्रयोजनेषु मौलीभूतः श्रेष्ठः वर्तते। इत्थं लोकोत्तरवर्णना निपुण कविकर्म रूपं यत् काव्यं वर्तते तत् काव्यं सकल प्रयोजन मौलीभूतं रसास्वादन संभूतं विगलित विद्यांतरम आनंदम समनंतरमेव करोति इति वृत्तिग्रन्थः संपद्यते। वृत्तौ कांता संमित इति उक्तम्। अतः कांता संमितत्वं तत्र काव्ये प्रतिपादितम्। तर्हि काव्यं कांतातुल्यं यदि भवति तर्हि अन्यत् वेदादिशास्त्रं किं तुल्यं वर्तते, किं संमितत्वं तत्र वर्तते इत्यादि तत्र जिज्ञासा भवति। अतः अग्रिमः वर्तते वेदादिशास्त्रेभ्यः इत्यादि